help others. Hare Krishna. Sutra number 31 from Mukunda Mala Stotram. We have completed 30 verses. We have learnt also the 31st verse word by word, and today we will sing it in the tune. Suprabhatam tune, which we have been singing throughout Mukunda Mala Stotram. Listen properly and repeat thereafter. शत्रुच्छेदैकमन्त्रं सकलम् उपनिषद्वाक्यसम्पूज्य मन्त्रम् Each line we will repeat twice in the tune, and if needed even more, because each line is little bit bigger and we have to master the shloka. Shatruchedaikamantram sakalam upanishadvakya sampujya mantram. Samsarocheda mantram samuchita tamasa sangha niryana mantram. Samsarocheda mantram samuchita tamasa sangha niryana mantram. Sarvaishwaryaika mantram vyasana bhujaga sandashta santrana mantram. Sarvaishwaryaika mantram vyasana bhujaga sandashta santrana mantram. Juve Shri Krishna mantram japa japa satatam janma safalya mantram. Juve Shri Krishna mantram japa japa satatam janma safalya mantram. Juve Shri Krishna mantram japa japa satatam janma safalya mantram. Juve Shri Krishna mantram japa japa satatam janma safalya mantram. Two line tune me am singing. Shatruchedaica mantram sakalam upanishadvakya sampujya mantram. Samsarocheda mantram samuchita tamasa sangha niryana mantram. Shatruchedaica mantram sakalam upanishadvakya sampujya mantram. Samsarocheda mantram samuchita tamasa sangha niryana mantram.
शत्रुच्छेदैकमन्त्रं सकलं समसङ्गनिर्याणमन्त्रम् सर्वैश्वर्यैकमन्त्रं व्यसनभुजगसन्दष्टशन्त्राणमन्त्रम् जिह्वे श्रीकृष्णमन्त्रं जप जप सततं जन्म साफल्यमन्त्रम् जीवे श्रीकृष्णमन्त्रं जप सर्वैश्वर्यैकमन्त्रं व्यसनभुजगसन्दष्टसन्त्राणमन्त्रम् जिह्वे श्रीकृष्णमन्त्रं जप जप सततं जन्म साफल्यमन्त्रम् जीवे श्रीकृष्णमन्त्र जप जप सततं One more time. सर्वैश्वर्यैकमन्त्रं व्यसनभुजगसन्दष्टसन्त्राणमन्त्रम् जिह्वे श्रीकृष्णमन्त्रं जप जप सततं जन्म साफल्यमन्त्रम् Entire shloka in the tune. Listen carefully and recite nicely to the extent possible afterwards. Full shloka. शत्रुच्छेदैकमन्त्रं सकलम् उपनिषद्वाक्यसम्पूज्यमन्त्रम् संसारोच्छेदमन्त्रं समुचिततमससङ्घनिर्याणमन्त्रम् सर्वैश्वर्यैकमन्त्रं व्यसनभुजगसन्दष्टसन्त्राणमन्त्रम् जिह्वे श्रीकृष्णमन्त्रं जप जप सततं जन्म साफल्यमन्त्रम् श्रीकृष्णमन्त्र जप जप सततं जन्म साफल्यमन्त्रम् One more time. शत्रुच्छेदैकमन्त्रं सकलम् उपनिषद्वाक्यसम्पूज्यमन्त्रम् संसारोच्छेदमन्त्रं समुचिततमससङ्घनिर्याणमन्त्रम् सर्वैश्वर्यैकमन्त्रं व्यसनभुजगसन्दष्टसन्त्राणमन्त्रम् जिह्वे श्रीकृष्णमन्त्रं जप जप सततं जन्म साफल्यमन्त्रम्
जीवे जिह्वे श्रीकृष्ण श्रीकृष्ण मंत्र जप जप जन्मकं जन्मकाफलमन्त्रम् Sutra number 32. Vyamoha prashama aushadham muni manaha vritti pravritti aushadham daitya indra aarti kara aushadham tribhuvane sanjeevana eka aushadham bhakta atyanta hita aushadham bhaya pradvamshana eka aushadham श्रेयः प्राप्ति कर औषधम पिब मनः श्री कृष्ण दिव्य औषधम. Like in the previous shloka, mantram got repeated. In this shloka, aushadham word is repeated again and again in different contexts. Line by line बोलेंगे, ये भी जरा लंबा कड़ी है. Listen properly, recite properly. व्यामोह प्रशमौषधम मुनि प्रशमौषधम. Full line, please wait. व्यामोह प्रशमौषधम मुनि मनोवृत्ति प्रवृत्त्यौषधम. व्यामोह प्रशमौषधम मुनि मनोवृत्ति प्रवृत्त्य औषधम. प्रवृत्त्य करके खुलना नहीं है उधर, प्रवृत्त्यौषधम ऐसा जोड़कर बोलना. ठीक है, ईच लाइन दो बार बोलेंगे, लंबा लाइन है. व्यामोह प्रशमौषधम मुनि मनोवृत्ति प्रवृत्त्यौषधम. दैत्येन्द्रार्तिकरौषधम त्रिभुवने संजीवनैकौषधम. दैत्येन्द्रार्तिकरौषधम त्रिभुवने संजीवनैकौषधम. भक्तात्यन्तहितौषधम भवभय प्रध्वंसनैकौषधम. भक्तात्यन्तहितौषधम
भव भय प्रध्वंसनैकौषधम् भक्तात्यन्तौषधम् भवभय औषधम् सनैकौषधम् श्रेय प्राप्तिकरौषधम् पिब मनः श्रीकृष्ण दिव्यौषधम् श्रेयप्राप्तिकरौषधम् पिब मनु श्रीकृष्ण दिव्यौषधम् श्रेय प्राप्तिकरौषधम् पिब मनः श्रीकृष्ण दिव्यौषधम् श्रेयप्राप्तिकरौषधम् पिब श्रीकृष्ण दिव्योषधम्। दो लाइन अच्छी तरह से सुन के दोहराना। व्यामोह प्रशमौषधम मुनि मनोवृत्ति प्रवृत्त्यौषधम दैत्येन्द्रार्तिकरौषधम त्रिभुवने संजीवनैकौषधम अप्रशमौषधौ दैत्यान्त्रिकरौषधं त्रिभुवन संजीवकनैककोषधम् भक्तात्यन्तहितौषधम् भवभय प्रध्वंसनैकौषधम् श्रेय प्राप्तिकरौषधम् पिब मनः श्रीकृष्ण दिव्यौषधम् भक्त्यान्तितौषधमभवभयप्रध्वंसनैकौषधम् प्राप्तिकरोषधं पिब मनः श्रीकृष्ण दिव्योषधम्। पूरा श्लोक अच्छी तरह से सुनकर अच्छी तरह से दोहराना। व्यामोह प्रशमौषधम मुनि मनोवृत्ति प्रवृत्त्यौषधम दैत्येन्द्रार्तिकरौषधम त्रिभुवने संजीवनैकौषधम भक्तात्यन्तहितौषधम भवभय प्रध्वंसनैकौषधम श्रेय प्राप्तिकरौषधम पिब मनः श्रीकृष्ण दिव्यौषधम व्यामोहप्रशमौषधं दैत्यान्त्रिकरौषधं त्रिभुवन संजीवनैकौषधम् दैत्यान्तिकरौषधं भवभयप्रध्वंसनैकौषधम् श्रेयप्राप्तिकरौषधं पिब मनः श्रीकृष्ण दिव्यौषधम्। Translation. O mind, Kulasekara Alvar is addressing his mind. Please drink the transcendental medicine of Sri Krishna's glories. It is the perfect medicine for curing the disease of bewilderment, for inspiring sages to engage their minds in meditation, and for tormenting the mighty Daitya demons. It alone is the medicine for restoring the three worlds to life and for bestowing the unlimited blessings on the Supreme Lord's devotees. Indeed, it is the only medicine that can destroy one's fear of material existence and lead one to the attainment of the supreme good. भी हम लाइन बाय लाइन ट्यून में सीखेंगे. Beautiful shloka. How Alvar has put Aushadam in each line. Beautifully framed sentences. Vyamoha prashamaushadam muni mano vritti pravrutyaushadam
व्यामोहप्रशमौषधं मुनिमनोवृत्तिप्रवृत्त्यौषधम् व्यामोहप्रशमौषधं मुनिमनोवृत्तिप्रवृत्त्यौषधम् व्यामोहप्रशमौषधं मुनिमनोवृत्तिप्रवृत्त्यौषधम् दैत्येन्द्रार्तिकरौषधं त्रिभुवने सञ्जीवनैकौषधम् दैत्येन्द्रादिकरौषधं त्रिभुवने सञ्जीवनैकौषधम् दैत्येन्द्रार्तिकरौषधं त्रिभुवने सञ्जीवनैकौषधम् भक्तात्यन्तहितौषधं भवभय प्रध्वंसनैकौषधम् भक्तात्यन्तहितौषधं भवभय प्रध्वंसनैकौषधम् भक्त्यात्यन्तहितौषधं भवभयध्वंसनैकौषधम् श्रेयप्राप्तिकरौषधं पिबमनः दिव्यौषधम् श्रेयप्राप्तिकरौषधं श्रीकृष्णदिव्यौषधम् श्रेयप्राप्तिकरौषधं पिबमनः श्रीकृष्णदिव्यौषधम् श्रेयप्राप्तिकरौषधं पिबमनः श्रीकृष्णदिव्यौषधम् दो लाइन व्यामोहप्रशमौषधं मुनिमनोवृत्तिप्रवृत्त्यौषधम् दैत्येन्द्रार्तिकरौषधं त्रिभुवने सञ्जीवनैकौषधम् व्यामोहप्रशमौषधं मुनिमनोवृत्तिप्रवृत्त्यौषधम् दैत्येन्द्रार्तिकरौषधं त्रिभुवने सञ्जीवनैकौषधम् भक्तात्यन्तहितौषधं भवभय प्रध्वंसनैकौषधम् श्रेयप्राप्तिकरौषधं पिबमनः श्रीकृष्णदिव्यौषधम् भक्तात्यन्तहितौषधं भवभय प्रध्वंसनैकौषधम् श्रेयप्राप्तिकरौषधं पिबमनः श्रीकृष्णदिव्यौषधम्
श्रेयःप्राप्तिकरौषधम् श्रेयःप्राप्तिकरौषधम् पिब मनः श्रीकृष्णदिव्यौषधम् पूरा श्लोक। व्यामोह प्रशमौषधं मुनिमनोवृत्ति प्रवृत्त्यौषधम् दैत्येन्द्रार्तिकरौषधं त्रिभुवने सञ्जीवनैकौषधम् भक्तात्यन्तहितौषधं भवभय प्रध्वंसनैकौषधम् श्रेयःप्राप्तिकरौषधं पिब मनः श्रीकृष्ण दिव्यौषधम्। प्रशमौषधं मुनिमनोवृत्तिप्रवृत्त्यौषधं दैत्येन्द्रादिकरौषधं त्रिभुवनैकौषधं श्रीकृष्णदिव्यौषधम्। One more attempt. व्यामोह प्रशमौषधं मुनिमनोवृत्ति प्रवृत्त्यौषधम् दैत्येन्द्रार्तिकरौषधं त्रिभुवने सञ्जीवनैकौषधम् भक्तात्यन्तहितौषधं भवभयप्रध्वंसनैकौषधम् श्रेयःप्राप्तिकरौषधं पिब मनः श्रीकृष्ण दिव्यौषधम्। Beautiful shloka. Let us see the next verse. Krishna Tvadiya Pada Pankaja Antam Adya Eva Me Vishatu Manasa Raja Hamsa Prana Prayana Samaye Kapha Vata Pittaihi Kantha Avarodhana Vidhau Maranam Utaha Te. Very wonderful shloka for contemplation. Krishna Tvadiya Pada Pankaja Panjarantam Krishna Tvadiya Pada Pankaja Panjarantam. Many people have not recited fully or wrongly. Krishna Tvadiya Pada Pankaja Panjarantam
अद्यैव मे विशतु मानस राजहंसः प्राणप्रयाणसमये कफवातपित्तैः कंठावरोधनविधौ स्मरणं कुतस्ते दो लाइन कृष्ण त्वदीय पद पंकज पंजरान्तम् अद्यैव मे विशतु मानस राजहंसः कृष्ण त्वदीय पद पंकजपञ्जरान्तं प्राणप्रयाणसमये कफवातपित्तैः कंठावरोधनविधौ स्मरणं कुतस्ते कृष्ण त्वदीय पद पंकज पंजरान्तम् अद्यैव मे विशतु मानस राजहंसः प्राणप्रयाणसमये कफवातपित्तैः कंठावरोधनविधौ स्मरणं कुतस्ते कृष्ण अद्वैव मे विशतु मानसि समये कफवातपित्तैर्धनविधौ स्मरणं कुतस्ते. Kulasekara Alvar is addressing Krishna and asking, O Lord Krishna, at this moment let the royal swan of my mind enter the tangled stems of the lotus of your feet. How will it be possible for me to remember you at the time of death, when my throat will be choked up with mucus, bile and air? People continue to talk. हर एक लाइन ट्यून में हम सीखेंगे. कृष्ण त्वदीय पद पंकज पंजरान्तम् कृष्ण कृष्ण त्वदीय पद पंकज पंजरान्तम् अद्यैव मे विशतु मानस राजहंसः अद्यैव मे विशतु मानस राजहंसः प्राणप्रयाणसमये कफवातपित्तैः प्राणप्रयाणसमये कफवातपित्तैः कंठावरोधनविधौ स्मरणं कुतस्ते कंठावरोधनविधौ स्मरणं कुतस्ते दो लाइन.
कृष्णत्वदीयपदपङ्कजपञ्जरान्तम् अद्यैव मे विशतु मानसराजहंसः कृष्ण त्वदीय त्वदीय पदान्तरान्तम् अद्यैव मे विशतु मानसराजहंसः कृष्णत्वदीयपदपङ्कजपञ्जरान्तम् अद्यैव मे विशतु मानसराजहंसः कृष्ण पदपङ्कजपञ्जरान्तम् अद्यैव मे विशतु मानसराजहंसः प्राणप्रयाणसमये कफवातपित्तैः कण्ठावरोधनविधौ स्मरणं कुतस्ते समये कण्ठावरोधनविधौ रणं कुतस्ते प्राणप्रयाणसमये कफवातपित्तैः कण्ठावरोधनविधौ स्मरणं कुतस्ते प्रयाणसमये कफवातपित्तैः कण्ठावरोधनविधौ रणं कुतस्ते कृष्णत्वदीयपदपङ्कजपञ्जरान्तम् अद्यैव मे विशतु मानसराजहंसः प्राणप्रयाणसमये कफवातपित्तैः कण्ठावरोधनविधौ स्मरणं कुतस्ते पदपङ्कजपञ्जरान्तम् अद्यैव मे इव मे विशतु मानसराजहंसमये प्रयाणसमये कण्ठावरोधनविधौ मरणं कुतस्ते More time. कृष्णत्वदीयपदपङ्कजपञ्जरान्तम् अद्यैव मे विशतु मानसराजहंसः प्राणप्रयाणसमये कफवातपित्तैः कण्ठावरोधनविधौ स्मरणं कुतस्ते कृष्ण पञ्जरान्तम् मे विशतु प्राणप्रयाणसमये कण्ठावरोधनविधौ सीखा हुआ श्लोक एक बार पारायण होगा मेरे से सूत्र 31 to 33. I request people to remain silent. शत्रुच्छेदैकमन्त्रं सकलम् उपनिषद्वाक्यसम्पूज्य मन्त्रम् संसारोच्छेदमन्त्रं समुचितस्तमस सञ्च निर्याणमन्त्रम् सर्वैश्वर्यैकमन्त्रं व्यसनभुजगसन्दष्टसन्त्राणमन्त्रम् जुवे श्रीकृष्णमन्त्रं जप जप सततं जन्म साफल्यमन्त्रम्. Verse 32. व्यामोहप्रशमौषधं मुनिमनोवृत्तिप्रवृत्त्यौषधम् दैत्येन्द्रार्तिकरौषधं त्रिभुवने सञ्जीवनैकौषधम् भक्तात्यन्तहितौषधं भवभयप्रध्वंसनैकौषधम्
श्रेयप्राप्तिकरौषधं पिबमनः श्रीकृष्ण दिव्यौषधम्. Verse 33. कृष्ण त्वदीय पद पंकज पंजरान्तम् अद्यैव मे विशतु मानस राजहंसः प्राण प्रयाण समये कफवात पित्तैः कंठावरोधन विधौ स्मरणं कुतस्ते. Repeat after me. Hare Krishna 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 Hare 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 Krishna, Krishna, Hare Krishna, Krishna Krishna, Hare Hare. Hare Rama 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 Hare Hare. Hare Rama, Rama, Hare Hare Rama, Rama, Rama Rama, Hare Hare.